श्रीगुरुभ्यो नमः। हरिः ओम्। गायत्री मंत्रः घनपाठः। ओम तत्सवितुः सवितुस्तत्सवितुर्वरेण्यं वरेण्यगुं सवितुस्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यगुं सवितुः सवितुर्वरेण्यं भर्गो भर्गो वरेण्यगुं सवितुः सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यो यो धियो धियो यो नो यो धियो धियो यो नः यो नो यो न प्रचोदयात् प्रचोदयान्नो यो न प्रचोदयात् न प्रचोदयात् प्रचोदयान्नो न प्रचोदयात् प्रचोदयादिति प्रचोदयात्। तत्सवितुस्तत्सवितुर्वरेण्यं वरेण्यगुं सवितुस्तत्सवितुर्वरेण्यं सवितुर्वरेण्यं वरेण्यगुं सवितुः सवितुर्वरेण्यं भर्गो भर्गो वरेण्यगुं सवितुः सवितुर्वरेण्यं भर्गः वरेण्यं भर्गो भर्गो वरेण्यं वरेण्यं भर्गो देवस्य देवस्य भर्गो वरेण्यं वरेण्यं भर्गो देवस्य भर्गो देवस्य देवस्य भर्गो भर्गो देवस्य धीमहि धीमहि देवस्य भर्गो भर्गो देवस्य धीमहि देवस्य धीमहि धीमहि देवस्य देवस्य धीमहि धीमहीति धीमहि धियो यो यो धियो धियो यो नो यो धियो धियो यो नः यो नो यो न प्रचोदयात् प्रचोदयान्नो यो न प्रचोदयात् न प्रचोदयात् प्रचोदयान्नो न प्रचोदयात् प्रचोदयादिति प्रचोदयात्। ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात्। ओमापो ज्योतिरसोमृतं ब्रह्म भूर्भुवः सुवरो। अथ अनेकदेवता गायत्री मन्त्रपारायणम्। ॐ पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्। पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्। पुरुषस्य विद्मसहस्राक्षस्य महादेवस्य धीमहि तन्नो रुद्र प्रचोदयात्। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि
तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दि प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दि प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दि प्रचोदयात् ॐ शान्ति शान्ति शान्तिः।